आजच्या व्हिडिओमध्ये आपण भगवान शिवजींचा अभिषेक करत असताना जे स्तोत्र गायलं जातं जे अष्टक गायलं जातं त्याचा पाठ आपण आज करणार आहोत अर्थात लिंगाष्टक या स्तोत्राचा आज आपण पाठ करणार आहोत चला तर सुरू करूयात अथ श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभाषितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहं करुणाकरलिङ्गम् रावणदर्पविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धिसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् दक्षसु दक्षसुयज्ञविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कुम्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गम् प्रणमामि सदाशिवलिङ्गम् देवगणार्जितसेवितलिङ्गम् भावेर्भक्तिभिरेव च लिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमुद्रवकारणलिङ्गम् अष्टदरिद्रविनाशितलिङ्गम् तत्र नमामि सदाशिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परात्परपरमात्मकलिङ्गम् तत्प्रणमामि शिवलिङ्गम् लिङ्गाश्वकमिदं पुण्यं य पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इति स्त्रीलिङ्गाष्टकं स्तोत्रम् सम्पूर्णम् श्रीशिवार्पणमस्तु ॐ नमः पार्वतीपतये हर हर महादेव